श्रीमङ्गलस्तोत्रम्। अस्य श्रीमङ्गलस्तोत्रमन्त्रस्य विरूपाङ्गिरसऋषिः अग्निर्देवता। गायत्री छन्दः भौमप्रीत्यर्थं जपे विनियोगः। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः। सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः। कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता
रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः
ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः
कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम
कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्ता वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च
तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायतेक्षणः लोहितो रक्तवर्णश्च
सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठे सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्धन्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वा नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् श्रीस्कन्दपुराणे मङ्गलस्तोत्रम् श्रीमङ्गलार्पणमस्तु।